श्री गुरुभ्यो नमः। ओं नमो ब्रह्मादिभ्यो ब्रह्मविद्या संप्रदाय कर्तृभ्यो वंश ऋषिभ्यो नमो महद्भ्यो नमो गुरुभ्यः। श्रीमता धर्मराजाध्वरीन्द्रेण प्रणीता वेदांत परिभाषा आरभ्यते। तत्र मंगलश्लोकः यदविद्याविलासेन भूतभौतिकसृष्टयः तं नौमि परमात्मानं सच्चिदानन्दविग्रहम्। पठ्यताम्। यदविद्याविलासेन भूतभौतिकसृष्टयः तं नौमि परमात्मानं सच्चिदानन्दविग्रहम्। तत्र श्रोतारः भवन्तः सर्वे म्यूट् कुर्वन्तु, अन्यथा ततः शब्दः आगच्छेत्। यदि कश्चन संशयः भवति वक्ष्यमाणेषु विषयेषु पश्चादपि प्रष्टुं शक्यते, दूरवाणीमाध्यमेन वा अन्यादृशरीत्या वा कथञ्चित् प्रष्टुं शक्यते। एवं यदविद्याविलासेन भूतभौतिकसृष्टयः भवन्ति तं परमात्मानं सच्चिदानन्दविग्रहं नौमि। क्रियापदं किमस्ति? नौमि। नौमि इति। कः धातुः? नुस्तुतौ इति धातुः। नुस्तुतौ तर्हि स्तुत्यर्थकधातुः। एवञ्च नौमि इत्यस्य स्तुतिं करोमि, स्तौमि इत्यर्थो लभ्यते। स्तुतिश्च वन्दनस्य अङ्गं, नमस्कारस्य अङ्गम् इति कृत्वा नमस्करोमि इत्येव तात्पर्यं पर्यवस्यति। कं नमस्करोमि इत्युक्ते परमात्मानं नमस्करोमि। कीदृशं परमात्मानम् इति चेत् विशेषणद्वयं। किं तत् विशेषणद्वयम्? यदविद्याविलासेन भूतभौतिकसृष्टयः तम् एवं सच्चिदानन्दविग्रहम्। यदविद्याविलासेन भूतभौतिकसृष्टयः भवन्ति तं परमात्मानम्, अपि च सच्चिदानन्दविग्रहं परमात्मानम्। सच्चिदानन्दः विग्रहः यस्य सः सच्चिदानन्दविग्रहः। विग्रह शब्दस्य स्वरूपम् इत्यर्थः। एवञ्च सच्चिदानन्दस्वरूपः, सद्रूपः, चिद्रूपः, आनन्दस्वरूपः। तस्मात् सच्चिदानन्दस्वरूपः अयं परमात्मा। तादृशं परमात्मानं नौमि इति लभ्यते। तत्र किं प्रमाणं? परमात्मा सच्चिदानन्दविग्रहः इत्यत्र सत्यं ज्ञानम् अनन्तं ब्रह्म इति श्रुतिः परमात्मस्वरूपं निर्दिशति, ब्रह्मस्वरूपं निर्दिशति, ब्रह्मणः स्वरूपलक्षणं समर्पयति। तत्र आनन्दशब्दो नास्ति यद्यपि, परन्तु अन्यत्र श्रुतौ वर्तते आनन्दो ब्रह्मेति व्यजानात्। एवञ्च तस्य स्वरूपम् आनन्दस्वरूपं सद्रूपं चिद्रूपं च भवति। चित् नाम ज्ञानम् इति एते सर्वे स्वरूपे प्रविष्टाः अंशाः। स्वरूपमेव एतेन परमात्मनः स्वरूपलक्षणं सूच्यते इति वदामः। अनन्तरं यद् अविद्याविलासेन भूतभौतिकसृष्टयः भवन्ति तं परमात्मानं। यदविद्याविलासेन, यस्य अविद्या यदविद्या, तस्याः विलासः यदविद्याविलासः, तेन किं भवति?
भूतभौतिकसृष्टयः भवन्ति तं परमात्मानम् इत्यनेन भूतभौतिकसृष्टिकारणत्वं सूच्यते। एवञ्च भूतभौतिकसृष्टिकारणं परमात्मानं नौमि इति अर्थो लभ्यते। तथा च भूतभौतिकसृष्टिकारणत्वं परमात्मनः लक्षणं, सच्चिदानन्दविग्रहत्वम् इति च लक्षणम्। तत्र सच्चिदानन्दविग्रहत्वम् इति तु स्वरूपलक्षणम् इति कथयामः। भूतभौतिकसृष्टिकारणत्वं तटस्थलक्षणम् इति च कथयामः। एतादृशः व्यवहारः शास्त्रे अस्ति। कः अनयोर्भेदः इति चेत् स्वरूपान्तर्गतमेव किञ्चिदादाय यदा लक्षणं कथ्यते तदानीं स्वरूपलक्षणम् इति व्यवहारः। यदा लक्षणं कथनीयं भवति तदा धर्मत्वं परिकल्पनीयं भवति। यद्यपि एते न धर्माः, सत्वं चित्वम् इत्युक्ते ब्रह्मणः सद्रूपत्वम् उच्यते। एवञ्च सद्रूपं ब्रह्म इत्युक्ते ब्रह्मणि किञ्चित् सत्यत्वं नाम कश्चन धर्मः, यद्यपि सत्यत्वम् इति कश्चन धर्मो न, तथापि धर्मत्वेन परिकल्प्य लक्षणं वदामः। तत् कथं लक्षणं भवति इत्यादिकं पश्चात् ज्ञातुं शक्यते। इदानीं सामान्यरूपेण निर्देशमात्रं क्रियते। लक्षणम् इति वक्तव्यं तदानीं धर्मत्वं परिकल्पनीयम्। एवञ्च धर्मत्वं परिकल्प्य स्वरूपान्तर्गतस्यैव अंशस्य धर्मत्वेन परिकल्पनां कृत्वा यदा लक्षणम् उच्यते तदा स्वरूपलक्षणम् इति व्यवहारः भवति। स्वरूप अनन्तर्गतस्यापि धर्मस्य लक्षणत्वं यदा विवक्ष्यते, लक्षणत्वेन यत्र उपस्थापनं क्रियते तत् तटस्थलक्षणम्। एवञ्च द्विविधं लक्षणं, स्वरूपलक्षणं तटस्थलक्षणं च। स्वरूपलक्षणं यस्य स्वरूपं श्रुत्या एव अवगन्तव्यं तत्र स्वरूपलक्षणस्य अपेक्षा वर्तते। श्रुत्या एव स्वरूपलक्षणं कथनीयम्। यत्र तु स्वरूपं मानान्तरेण ज्ञातुं शक्यते तत्र असाधारणधर्ममात्रं निर्देष्टव्यम्। यतः स्वरूपं प्रसिद्धमस्ति। उष्णस्पर्शवत् तेजः इति तेजसः लक्षणमुच्यते तर्कसङ्ग्रहे। तेजो नाम किम् इति तु लोके प्रसिद्धमस्ति। तस्य स्वरूपं प्रत्यक्षादिवेद्यमस्ति। तर्हि तत्र परिचयार्थम् इतरव्यावृत्त्यर्थम् उष्णस्पर्शवत्वम् इति लक्षणं तटस्थलक्षणम् इति वक्तुं शक्यते। तदुच्यते। यत्र तु स्वरूपमपि श्रुत्या एव अवगन्तव्यं तस्य परिचायकधर्मः सोऽपि श्रुत्या एव वक्तव्यः, तत्र उभयं निर्दिश्यते। तस्मात् एतादृशलक्षणद्वयं मेलयित्वा इदं मङ्गलपद्यं कृतमस्ति। तत्र इदानीं किञ्चित् व्याख्यानं कुर्मः। यदविद्याविलासेन भूतभौतिकसृष्टयः भवन्ति इत्युक्तं। तत्र कः अभिप्रायः? भूतानि च भौतिकानि च भूतभौतिकानि, तेषां सृष्टिः, तेषां सृष्टयः भूतभौतिकसृष्टयः। ताः सृष्टयः कथं भवन्ति इत्युक्ते यद् अविद्याविलासेन भवन्ति इत्युक्ते कोऽर्थः, तत्र किं प्रमाणम् इत्यादिकं वक्तव्यम्। श्रुतिरेव प्रमाणम्। अत्र भूतं भौतिकम् इति शब्दद्वयम्। भूतानि इत्युक्ते कानि? पंचभूतानि। पंचभूतानि भवन्ति। वस्तुगत्या भूतशब्दस्य
प्राणिष्वपि रूढिरस्ति पञ्चभूतेष्वपि रूढिरस्ति आकाशादि पञ्चभूतेष्वपि रूढिरस्ति प्राणिष्वपि रूढिरस्ति परन्तु अत्र भूतभौतिकसृष्टयः भवन्ति इत्युक्तं तत्र भौतिकशब्दः योजितः भूतञ्च भौतिकञ्च एवञ्च भौतिकशब्दसमभिव्याहारः यदा भवति भौतिकशब्दयोगेन यदा भूतशब्दः पठ्यते तदा भूतशब्देन पञ्चभूतान्येव गृह्यन्ते इत्येकम् अपरञ्च भूतशब्देन जीवानां ग्रहणे जीवानां सृष्टिर्वक्तव्या भवति सृष्टिस्तु नेष्यते जीवानाम् अनादित्वाङ्गीकारात् जीव ईशो विशुद्धाचित् तथा जीवेशयोर्भिदा अविद्या तच्चितोर्योगः षडस्माकमनादयः इति एते अनादि स्वरूपेण अनादिपदार्थाः इति गणिताः एतेषाम् उत्पत्तिर्नास्त्येव तस्मात् अत्र सृष्टिर्वक्तव्या इति कृत्वा सृज्यमानस्यैव अत्र ग्रहणं कर्तव्यं तस्मात् भूतशब्देन अत्र पञ्चभूतान्येव गृह्यन्ते भौतिकशब्देन भूतविकाराः गृह्यन्ते भूतैर्निर्मिताः भौतिकपदार्थाः गृह्यन्ते घटपटादयोपि गृह्यन्ते एतेषां सर्वेषां सृष्टिं प्रति कारणीभूतः परमात्मा इत्युच्यते तत्र किं प्रमाणम् इत्युक्ते अनेकाः श्रुतयः अत्र प्रमाणभूताः भवन्ति प्रसिद्धा श्रुतिरस्ति तैत्तिरीयश्रुतिः यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति तत्र स्पष्टमेव भूतानां सृष्टिरुक्ता यतो वा इमानि भूतानि जायन्ते ब्रह्मणः सकाशात् भूतसृष्टिरुक्ता इदानीं परन्तु यदा इयं श्रुतिः उदाह्रियते तदा किञ्चित् आलोचनीयं भवति तत्र तु भूतशब्दस्य जीवपरत्वम् उच्यते वा पञ्चभूतपरत्वम् उच्यते वा यतो वा इमानि भूतानि जीवपरत्वं वक्तव्यं किमर्थं जीवपरत्वं वक्तव्यम् इत्युक्ते जीवन्ति इत्यस्ति यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति जीवप्राणधारणे इति धातुः तस्मात् जीवपरत्वं वक्तव्यं परन्तु तदानीम् अयं प्रश्नः आयाति जीवाः जायन्ते इति कथं जीवानाम् उत्पत्तिर्न वक्तव्या स्वरूपेण अनादित्वं वक्तव्यम् इति जीवानां स्वरूपेण उत्पत्तिः स्यात् तर्हि कृतः न अकृताभ्यागमादिदोषप्रसङ्गः इति वयं जानीमः शास्त्रान्तरेपि पठितं भवति तस्मात् जीवानां स्वरूपेण उत्पत्तिः न वक्तुं शक्यते तर्हि किं कर्तव्यम् इत्युक्ते यद्यपि भाष्यकारैः यतो वा इमानि भूतानि इत्युक्त्वा भूतानि ब्रह्मादिस्तम्भपर्यन्तानि इत्येव जीवानामेव ग्रहणं कृतं किमर्थम् इत्युक्ते येन जातानि जीवन्ति इति वर्तते इति कृत्वा परन्तु तथापि अग्रे किं लिखितं जीवानां स्वरूपेण उत्पत्तिर्न वक्तुं शक्यते इति कृत्वा जीवस्य उत्पत्तिर्नाम जीवस्य यः उपाधिः तस्य उत्पत्तिः जीवस्य उपाधिर्नाम अन्तःकरणं वा भवति स्थूलशरीरं वा भवति एवञ्च जीव उपाधेः उत्पत्तिमादाय जीवस्य उत्पत्तिः तत्र उपचारेण उच्यते तया श्रुत्या इति अभिप्रायः जीव उपाधेः एव तर्हि उत्पत्तिः वक्तव्या तत्र सन्देहो नास्ति जीव उपाधिं गृह्णीमश्चेत् अवश्यं पञ्चभूतानाम् उत्पत्तिः इत्येव पर्यवस्यति अन्ततो गत्वा भूतानां भौतिकानां च उत्पत्तिः इत्येव पर्यवसानं तत्रैव भवति तेषामेव सृज्यमानत्वयोग्यत्वात् अस्तु इतः परं यद् अविद्याविलासेन भूतभौतिकसृष्टयः भवन्ति इत्युक्तं तत् केनाभिप्रायेण यद् अविद्याविलासेन यस्य अविद्या यदविद्या परमात्मनः अविद्याविलासः यः भवति तेनैव अयं प्रपञ्चः सृज्यते इति वर्तते एतत् कुतः इत्युक्ते अद्वैतशास्त्राभिप्रायेण एवमेव वक्तव्यं
जगतः मिथ्यात्वं स्वीकृतमस्ति, मिथ्यात्वं च मायामयत्वेन वक्तव्यं। तस्मात् मायिकस्यैव प्रपञ्चस्य सृष्टिं करोति परमात्मा इत्येव श्रुतितात्पर्येण निश्चितमस्ति। तदनुसारेण श्लोकः प्रणीयते यद् अविद्याविलासेन इति। इदानीं शङ्का भवति, अविद्याविलासेन क्रियते वा मायाविलासेन क्रियते वा? परमात्मनः माया खलु सृष्टिं प्रति कारणत्वेन वक्तव्या, तर्हि अविद्याविलासेन इति कुतः लिख्यते इति चेत् माया अविद्या इति वस्तुतः पदार्थद्वयम् इति न अभिप्रायः। माया अविद्या इति द्वाभ्यां शब्दाभ्याम् एक एव पदार्थः कथ्यते। पर्यायशब्दः, पर्यायशब्दः इत्यपि न वक्तव्यं, यतः प्रवृत्तिनिमित्तं भिद्यते। पर्यायशब्दः इति कुत्र व्यवहारः इत्युक्ते यत्र प्रवृत्तिनिमित्तभेदो नास्ति, घटः कलशः इत्यादि स्थले प्रवृत्तिनिमित्तभेदो नास्ति, जाति घटत्वमेव प्रवृत्तिनिमित्तम्। एवञ्च वस्तुगत्या पर्यायत्वं प्रवृत्तिनिमित्त ऐक्ये सति वक्तव्यं। प्रवृत्तिनिमित्तभेदे सति पर्यायत्वं नास्ति, परन्तु द्वाभ्यां धर्माभ्याम् उपस्थाप्यमानस्तु पदार्थः एकः इति भवति। तर्हि अविद्याशब्देन उच्यते, मायाशब्देन उच्यते। अविद्या इति कुतः उच्यते? विद्याविरोधित्वेन रूपेण। विद्या विद्यया निवर्त्यते, एवञ्च विद्यानिवर्त्यत्वेन रूपेण अविद्या इति उच्यते। विद्या नाम तत्त्वज्ञानं। यद्विषयकं तत्त्वज्ञानं तेन तद्विषयिणी अविद्या निवर्त्यते इति तु प्रसिद्धम्। एवञ्च विद्यानिवर्त्यत्वेन रूपेण सः पदार्थः यदा उच्यते तदा अविद्या इति शब्देन निर्दिश्यते, अज्ञानमित्यर्थः। माया इति कुतः कदा उच्यते इत्युक्ते मोहकशक्तित्वेन। स्वाश्रयम् अव्यामोहयन्ती अन्यान् मोहयन्ती या शक्तिः सा माया। स्वाश्रयम् अव्यामोहयन्ती इत्युक्ते यः मायावान् अस्ति, मायावी यः वर्तते, तस्य मोहो नास्ति। यथा ऐन्द्रजालिकः स्वकीयया मायया शक्तिविशेषेण अविद्यमानं प्रदर्शयति सभ्यानां कृते। तत्र ऐन्द्रजालिकस्य मोहो नास्ति, सभ्यानामेव मोहः, अन्यथा प्रतीतिः तेषामेव भवति। तर्हि स्वाश्रयम् अव्यामोहयन्ती अन्यान् मोहयति, तादृशी शक्तिः माया इति शब्देन उच्यते। इत्युक्ते अविद्याशब्देन यः पदार्थः उक्तः अज्ञानं, तदेव अज्ञानं मायाशब्देनापि उच्यते। केन रूपेण? मोहकशक्तित्वेन रूपेण। मोहकशक्तित्वेन रूपेण माया अविद्यापदेन अज्ञानत्वेन रूपेण उच्यते। अज्ञानत्वेन रूपेण अविद्यापदेन उच्यते, मोहकशक्तित्वेन मायापदेन उच्यते इत्येवम् अभिप्रायः अवगन्तव्यः। प्रकृते च तत्र एवं रूपेण उच्यते इति आकरग्रन्थेषु द्रष्टुं शक्यते, परन्तु वस्तुगत्या इदानीं शास्त्रग्रन्थेषु कथं भवति इत्युक्ते प्रायेण एतादृशं प्रवृत्तिनिमित्तम् अनालोच्यापि पर्यायपदमिव व्यवहारो द्रष्टुं शक्यते, तावदेव। एवञ्च यदविद्याविलासेन यस्य परमात्मनः अविद्या, तस्याः अविद्यायाः विलासेन इमाः भूतभौतिकसृष्टयः भवन्ति इत्युक्तम्। विलासेन इत्युक्ते अर्थद्वयं चिन्तयितुं शक्यते। विलासो नाम विक्षेपः। अविद्यायाः अथवा अज्ञानस्य शक्तिद्वयमस्ति इति ज्ञायते। किं तत्? आवरणं विक्षेपश्च। आवरणं विक्षेपश्च। आवरणशक्तिः विक्षेपशक्तिः इति शक्तिद्वयमस्ति। तत्र शुक्तौ रजतभ्रमः यत्र भवति, तत्र रजतं यत् तत्र प्रतीयते तत् रजतं विक्षेपशब्देन उच्यते। शुक्ति अविद्यायाः, शुक्तिविषयक अविद्यायाः विक्षेपः भवति रजतम् इति। तस्मात् अविद्याविलासो नाम अविद्याविक्षेपः इति वक्तुं शक्यते। एवञ्च मायायाः अथवा अविद्यायाः विक्षेप एव अयं सर्वोऽपि प्रपञ्चः इति। अयं सर्वोऽपि प्रपञ्चः विक्षेप एव, विक्षेपजन्यः न विक्षेप एव। अत एव मया उक्तं शुक्तेः शुक्त्यविद्यायाः विक्षेपो भवति रजतं, विक्षेपजन्यं न, विक्षेप एव रजतम् इत्युच्यते।
तद्वदेव अयं बाह्यप्रपञ्चः व्यावहारिकप्रपञ्चः इत्युच्यते। अयं सर्वोऽपि व्यावहारिकप्रपञ्चः परमात्मनः अविद्यायाः अथवा मायायाः विक्षेप एव। एवं यदि अर्थवर्णनं क्रियते तर्हि यदविद्याविलासेन इत्युक्ते यदविद्याविक्षेपेण भूतभौतिकसृष्टयः भवन्ति इत्यर्थो भवति। परन्तु विक्षेप एव भूतभौतिकसृष्टिः इति खलु अर्थः वक्तव्यः। तर्हि अभेदे तृतीया इति वक्तव्यम्। धान्येन धनवान् इत्यत्र यथा धान्यमेव धनं तद्वत् यदविद्याविलासात्मिका भूतभौतिकसृष्टिः यदविद्याविलास एव भूतभौतिकसृष्टिः सृष्टयः इति अभेदतृतीया इति योजनीयम्। अथवा विलासशब्देन अविद्यावृत्तयः उच्यन्ते। अविद्यावृत्तयः इत्युक्ते परमात्मनः सङ्कल्परूपाः वृत्तयः। परमात्मा सङ्कल्पं करोति तदैक्षत बहुस्यां प्रजायेयेति तदैक्षत इति वर्तते। ईक्षणं करोति। ईक्षणं नाम सङ्कल्पः। इदमिदानीं स्रष्टव्यम् इति सृष्टिविषयकसङ्कल्पं कृत्वा अनन्तरं सृजति इत्यस्ति श्रुतेः निर्देशः वर्तते। तर्हि इदं किम् इत्युक्ते परमात्मनः सङ्कल्पः इति वक्तव्यम्। सङ्कल्पो नाम ज्ञानविशेषः। एवञ्च एतदनुसारेण परमात्मनि किञ्चित् जन्यज्ञानं स्वीकर्तव्यं भवति। जन्यज्ञानं स्वीक्रियते। नैयायिकानामिव नित्यज्ञानम् इति न, जन्यज्ञानमपि स्वीक्रियते। यतः श्रुतेर्निर्देशान्यथानुपपत्या सृष्टि अव्यवहितपूर्वकालीनसङ्कल्पः तात्कालिकः वर्तते। तादृशसङ्कल्पप्रतिपादकश्रुतेः समर्थनाय किं क्रियते? जन्यज्ञानम् इति किञ्चित् स्वीक्रियते। तत् किं जन्यज्ञानं नाम? परमात्मनि विद्यमानं जन्यज्ञानम्, उत्पद्यमानं किञ्चित् ज्ञानं। तत् किं? कः पदार्थः? वृत्तिः इति वक्तव्यम्। अस्माकमपि जीवानां जन्यज्ञानं कथं निरूप्यते? वृत्तिरूपम् इति निरूप्यते। अन्तःकरणस्य वृत्तयो भवन्ति। जीवानाम् अन्तःकरणवृत्तयो भवन्ति। इमाम् अन्तःकरणवृत्तिं स्वीकृत्यैव जीवानां जन्यज्ञानं निरूप्यते। तद्वत् परमात्मनः निरूपयितुं शक्यते वा? न शक्यते। किमर्थं न शक्यते इति चेत् परमात्मनः अन्तःकरणं नास्ति। न तस्य कार्यं करणं च विद्यते इति श्रुतेः। तस्य कार्यं करणं च न विद्यते। तत्र कार्यम् इति शब्देन स्थूलशरीरं गृह्यते, करणम् इति शब्देन सूक्ष्मशरीरं गृह्यते। इन्द्रियादिकं सर्वम्। एवञ्च मन आदिसमुदायो नास्ति, स्थूलशरीरं च नास्ति परमात्मनः इति श्रुत्या ज्ञायते। तस्मात् अन्तःकरणवृत्तिः इति किञ्चित् परमात्मनः निरूपयितुं न शक्यते। तर्हि परमात्मनः ज्ञानं नाम तत् किम् इति पृष्टे अविद्यावृत्तिः इति वक्तव्यम्। तस्य उपाधिभूता या अविद्या तत्रैव वृत्तिर्जायते अथवा माया। तस्याः मायायाः अथवा अविद्यायाः परिणामविशेषाः जायन्ते। यथा अन्तःकरणस्य परिणामविशेषाः अस्माकं जायन्ते, ज्ञानशब्देन व्यवह्रियन्ते, तद्वत् परमात्मनः अपि अविद्यावृत्तयः जायन्ते। एवञ्च इमे सङ्कल्पाः अविद्यावृत्तिरूपाः। तस्मात् यदविद्याविलासेन इत्यस्य इदानीं तृतीया एवं प्रयोज्यप्रयोजकभावः प्रयोजकत्वमर्थः। यतः सङ्कल्पप्रयुक्ता इयं सृष्टिः, सङ्कल्पप्रयुक्ता इयं सृष्टिः इति कृत्वा प्रयोज्यत्वं तृतीयार्थः इति वक्तुं शक्यते। एवञ्च यदविद्याविलासेन भूतभौतिकसृष्टयो भवन्ति तं परमात्मानं नौमि, सच्चिदानन्दविग्रहं तं परमात्मानं नौमि इत्येवं तटस्थलक्षणं स्वरूपलक्षणं च प्रतिपादितम्। परमात्मा इत्ययं शब्दः वस्तुगत्या अद्वैतग्रन्थेषु कुत्रचित् शुद्धं ब्रह्म इत्यर्थेपि प्रयुज्यते, कुत्रचित् ईश्वरः इत्युक्ते जगत् सृष्टिस्थितिलयकर्ता इत्यर्थे विशिष्टचैतन्यं,
विशिष्टचैतन्यं द्विविधं जीवरूपम् ईश्वररूपं च तत्र ईश्वरः इत्यभिप्रायेणापि विशिष्टचैतन्यम् इत्यभिप्रायेणापि किं प्रयुज्यते परमात्मा इति शब्दः प्रयुज्यते शुद्धं चैतन्यं निर्धर्मकं चैतन्यम् उपाध्यनवच्छिन्नं चैतन्यम् इत्यर्थेपि परमात्मा इति शब्दः प्रयुज्यते कथम् एवं शब्दप्रयोगः इत्युक्ते असंसारित्वेन रूपेण असंसारित्व शुद्धचैतन्यस्यापि तुल्यं परमात्मनः ईश्वरस्यापि तुल्यम् असंसारी इत्यभिप्रायेण यतोहि जीव एव संसारी ईश्वरोऽपि न संसारी शुद्धचैतन्यं तु संसारी नास्ति तत्र सन्देहो नास्ति ईश्वरः संसारी वा अविद्याश्रयत्वम् अस्ति संसारस्य नियामकत्वम् अस्ति सर्वम् उच्यते परन्तु संसारी इति व्यवहारो नास्ति तत् कस्मात् हेतोः इत्युक्ते संसारी इति कदा व्यवह्रियते संसारे विद्यमानान् विषयान् आदाय यः भोगम् अनुभवति सः संसारी इत्येव ईश्वरस्य भोगः अस्ति वा नास्ति किमर्थं नास्ति अस्तु ईश्वरस्य भोगः किमर्थं नाङ्गीक्रियते ईश्वरस्य भोगः कुतो नाङ्गीक्रियते यदि ईश्वरस्यापि भोगः अङ्गीक्रियेत को नाम भोगः फलभोक्तृत्वं भोगो नाम कः सुखदुःख अन्यतर साक्षात् सुखदुःख अन्यतर साक्षात्कारः इति उच्यते यद्यपि सुखदुःख अन्यतर साक्षात्कारः इत्यर्थे भोगशब्दस्य शक्तिर्नास्ति नैयायिकैः परिभाषया दुःखसाक्षात्कारोऽपि तत्र सङ्गृहीतः तावदेव दुःखं नास्ति न तथा न दुःखं नास्ति सुखम् इत्युक्तेपि विषयजन्यं सुखं नास्ति इति वक्तव्यं भोगशब्दस्तु न्यायशास्त्रे सुखदुःख अन्यतर साक्षात्कारः इत्यर्थे परिभाषया प्रयुज्यते लोके तु भोगशब्दः सुखसाक्षात्कारे एव प्रयुज्यते अयं भोगी इत्युक्ते यः दुःखम् अनुभवति सः भोगी इति व्यवहारः लोके नास्ति व्यवहारादिना खलु शक्तिग्रहः एवञ्च व्यवहारादिना यदा शक्तिर्गृह्यते तदा भोगी इति शब्दस्य सुखसाक्षात्कारवान् इत्यर्थे एव प्रयोगः तर्हि ईश्वरस्य सुखसाक्षात्कारो नास्ति वा ईश्वरः भोगी इति वक्तुं न शक्यते इत्युक्ते कथं न शक्यते कुतो न शक्यते ईश्वरस्य सुखसाक्षात्कारो नास्ति वा अस्ति जन्यसुखं नास्ति सुखस्वरूपत्वम् इति उच्यते तत् जीवस्यापि तुल्यम् आत्मा आनन्दस्वरूपः इति सामान्यतः श्रुतिरस्ति परन्तु जन्यसुखं नास्ति समीचीनं जन्यसुखं नास्ति इति कुतः जन्यसुखं नास्ति इत्युक्ते जन्यसुखं नाम विषयजन्यं विषयसम्पर्केण जायमानं सुखं जन्यसुखम् एतत्तु यदि ईश्वरस्य अस्ति इत्युच्येत तर्हि नित्यतृप्तत्वं भग्नं स्यात् ईश्वरः नित्यतृप्तः इति तु न स्यात् यतोहि ईश्वरोऽपि सुखप्राप्त्यर्थं विषयान्वेषणं करोति विषयं प्राप्य तत्सम्बन्धेन सुखमनुभवति इत्युक्ते तस्य नित्यतृप्तत्वं निरूपयितुं न शक्येत किञ्च तस्यापि संसारित्वं यदि स्यात् तर्हि संसारनियामकत्वं न स्यात् सोऽपि संसारी इत्युक्ते संसारनियामको न स्यात् तस्मात् संसारस्य निरङ्कुशं नियामकत्वं यदि वक्तव्यं स्वतन्त्रं नियामकत्वं यदि वक्तव्यं तर्हि तस्य असंसारित्वं वक्तव्यम् अपि च ईश्वरस्य यदि सुखं भवति विषयसम्बन्धेन सुखं भवति इत्युक्ते कर्माधीनं तत् इति वक्तव्यम् आपतति कर्माधीनं पुण्यपापाधीनम् अधीनमिति स्यात् पुण्यपापसम्बन्धोऽप्यस्ति पुण्यपापसम्बन्धेन सुखं जायते विषयसम्बन्धो जायते तेन सुखं जायते सर्वं यदि ईश्वरस्य यदि स्वीक्रियेत तर्हि ईश्वरत्वमेव न स्यात् तस्मात् ईश्वरस्य एतत् सर्वं न स्वीक्रियते स्वरूपानन्दाभिव्यक्तिस्तु भवति स्वरूपानन्दाभिव्यक्तिशब्दमात्रेण भोगः इति व्यवहारो नास्ति भोगः इति व्यवहारो नास्ति सुषुप्तौ जीवानामपि स्वरूपानन्दसाक्षात्कारः अङ्गीक्रियते परन्तु सुप्तः यः वर्तते तत्र भोगी इति व्यवहारः अस्ति चेदपि सः गौणः वस्तुगत्या शास्त्रीयरीत्या नास्ति इति वक्तव्यं
विषयसुखं नास्ति। एवञ्च विषयसुखम् अनुभवन् एव पुरुषः भोगी इति कथ्यते। नो चेत् का आपत्तिः इति चेत् मुक्तोपि स्वरूपानन्दम् अनुभवति। मुक्तस्य स्वरूपानन्दप्रकाशः अवश्यमस्ति, अन्यथा मोक्षस्य पुरुषार्थत्वं न स्यात्। मोक्षः पुरुषार्थः इति कुतः उच्यते? स्वरूपानन्दसाक्षात्कारः अविच्छिन्नः अस्ति इति कृत्वा मोक्षः पुरुषार्थः। तत्रापि तत्र भोगशब्दव्यवहारः स्यात्। मुक्तोपि भोगी इत्यापद्येत। मुक्ते भोगित्वव्यवहारः नास्ति। मुक्तः भोगी इति केनापि नोच्यते। कुतः नोच्यते इत्युक्ते यद्यपि आनन्दप्रकाशः वर्तते, परन्तु आनन्दाभिव्यक्त्यर्थं यः विषयान्वेषणं करोति, विषयाधीनम् आनन्दं यः इच्छति, स एव भोगी इति लोके व्यवहारः। विषयाधीनम् आनन्दं नेच्छति, नापेक्ष्यते, विषयाधीनः आनन्दः स्वरूपानन्दस्यैव अभिव्यक्तिर्वर्तते, तर्हि सः न भोगी इत्यस्ति। तर्हि विषयजन्यः सुखसाक्षात्कारः भोगः इति उक्तम्। विषयजन्यसुखसाक्षात्कार एव भोगः। तत् नैयायिकैः किमर्थं विषयजन्यः इति न निवेशितम् इत्युक्ते विषयजन्य एव अस्ति तस्य मते सुखसाक्षात्कारः। स्वरूपसुखम् इति किञ्चित् तस्य मते नास्ति इति कृत्वा तत् दलं न निवेशितं तावदेव इति। तस्मात् एतत् सर्वं प्रसङ्गात् उक्तं। परमात्मा इति शब्दः शुद्धचैतन्यपरतयापि प्रयुज्यते, संसारनियामक ईश्वरपरतयापि प्रयुज्यते ग्रन्थेषु। तत् सन्दर्भानुसारेण अवगन्तव्यम्। अत्र च नौमि इति वर्तते। नौमि इति यदा उच्यते तर्हि कश्चन भेदः कल्पनीयः। भेदं प्रकल्प्य एव नमस्कारकभावः निरूपयितुं शक्यते। तस्मात् अत्र जीवेश्वरभावेन विद्यमानं तत्त्वमेव तत्र ईश्वर एव ग्राह्यः, न तु शुद्धचैतन्यं। तस्य नमस्कार्यत्वं नास्ति इति कृत्वा परमात्मा इत्यनेन अत्र ईश्वर एव उच्यते। अपि च जगत् सृष्टिस्थितिलयकारणम् इति च उक्तम्। एवञ्च परमात्मा इत्यनेन जगन्नियामकः एव अत्र उच्यते। अद्वैतमते जीवेश्वरयोर्भेदो नास्ति इति खलु वर्तते। कथं तर्हि उपपद्यते इत्युक्ते पारमार्थिकदृष्ट्या भेदो नास्ति, व्यावहारिकः भेदः अस्ति। व्यावहारिकस्तु भेदः अङ्गीक्रियते। भेदस्तु अस्ति इत्येव। कीदृशः? व्यावहारिकः। तस्मात् पारमार्थिकेन अद्वैतेन विरोधो नास्ति। अद्वैतं तु पारमार्थिकं, भेदस्तु व्यावहारिकसत्ताकः। तस्मात् अनयोः विरोधो नास्ति। तर्हि विरोधपरिहाराय विपरीतं कल्प्यताम्। भेदः पारमार्थिकः, अद्वैतं व्यावहारिकम् इत्युच्यताम्। अद्वैतं श्रुत्या उक्तं तत्त्वमसि इत्यत्र, तत् व्यावहारिकं, भेदस्तु पारमार्थिकः इत्युच्यताम्। तर्हि नेहना नास्ति किञ्चन इत्यादि श्रुतिविरोधः। तदपेक्षया तद् वक्तुं शक्यते। श्रुतिविरोधस्तु सम्भवति, तदपेक्षया तथा कल्पयितुं न शक्यते। यतोहि अद्वितीयत्वस्य व्यावहारिकत्वं नास्ति। किमिदं व्यावहारिकं नाम किमित्युच्यते? व्यावहारिकं नाम व्यवहारोपयोगी खलु। मोक्षपर्यन्तव्यवहारोपयोगिनी या सत्ता सा व्यावहारिकसत्ता इत्युच्यते। मोक्षपर्यन्तव्यवहारोपयोगिनी या सत्ता सा व्यावहारिकसत्ता इत्युच्यते। अद्वैतं तु व्यवहाराय नोपयुज्यते। मोक्षपर्यन्तं व्यवहारः इत्युक्ते नियम्यनियामकभावादिप्रयुक्तः ईश्वरजीवादिभेदव्यवहार एव अपेक्षते। एवञ्च यत् तत्त्वं व्यवहाराय यथा उपयुज्येत तथा खलु कल्पनीयं। तस्मात् भेदस्यैव व्यावहारिकत्वं कल्पनीयं, न तु अद्वितीयत्वस्य। अतएव अव्यवहार्यं चतुर्थं मन्यन्ते इति अद्वैतं मन्यन्ते इति माण्डूक्य उपनिषदि उक्तम्। अव्यवहार्यत्वम् अव्यवहार्यमित्येव शब्दं प्रयुज्य अद्वैतं चतुर्थं मन्यन्ते। तुरीयं तत्त्वं किञ्चिदस्ति, तदेव अद्वैतम् इत्युच्यते, तद् अव्यवहार्यमित्युक्तम्। एवञ्च व्यावहारिकसत्ता कस्य देया इत्युक्ते यः पदार्थः व्यवहारोपयोगी तस्य व्यावहारिकसत्ता देया इत्यनेन औचित्येन भेद एव व्यावहारिकः। तञ्च व्यावहारिकं भेदम् आदाय सर्वोपि व्यवहारः प्रवर्तयितुं शक्यते। नमस्कारकभावादिकं सर्वम् उपपद्यते इत्येवं
अभिप्रेत्य तं परमात्मानं नौमि इत्युक्तम्। परमात्मा सृष्टिस्थितिलयकारणम् इति तु श्रुतौ दृश्यते, परन्तु अविद्याविलासेन सृष्टिं करोति इति कथं ज्ञायते इति कश्चित् प्रश्नः स्यात्। तत्र एकं निरूपणं तु कृतमेव, यतः परमात्मनः सङ्कल्पः वक्तव्यः, स च सङ्कल्पः प्रकारान्तरेण निरूपयितुं न शक्यते, तस्मात् अविद्यायाः एव परिणामः सः वक्तव्यः इत्यादिकम् एकम्। अपरं च ब्रह्मणः निर्गुणत्वं श्रुत्या ज्ञायते, निर्धर्मकत्वं ज्ञायते, अशब्दम् अस्पर्शम् अरूपम् अव्ययम् इत्यादि श्रुत्या धर्मशून्यत्वं गुणशून्यत्वं परमार्थतः ज्ञायते इति निर्णयः कृतः। एवं स्थिते प्रपञ्चसृष्टिकारणत्वं कथं तस्य सम्भवति? जगदुपादानत्वं च उच्यते श्रुत्या। उपादानत्वं च निर्गुणस्य शुद्धस्य पदार्थस्य जडप्रपञ्चाकारेण परिणममानत्वरूपम् उपादानत्वं वक्तुं न शक्यते। जडप्रपञ्चाकारेण परिणममानत्वरूपम् उपादानत्वं यथा मृत् घटाकारेण परिणमते, तद्वत् परमात्मा स्वस्वरूपं परित्यज्य प्रपञ्चाकारेण परिणमते इति कथं वक्तुं शक्यते? नैव वक्तुं शक्यते। तस्मात् परमात्मनः जगदुपादानत्वं न स्यात्। अस्तु, जगदुपादानत्वं किमर्थं स्वीक्रियते? जगदुपादानत्वं मास्तु इति चेत् अनेकासां श्रुतीनां विरोधो भवति। अनेकत्र श्रुतौ परमात्मनः जगदुपादानत्वम् उक्तं, सूचितं च। अहं बहु स्याम् इत्यनेन अहमेव स्याम् इति उच्यते। तर्हि ममैव अयं सर्वोऽपि प्रपञ्चः प्रकटीभावः इति बहुत्र उक्तमस्ति। अयमात्मा ब्रह्मैवेदं सर्वम् आत्मैवेदं सर्वम् इत्यादि श्रुत्या प्रपञ्चतादात्म्यमुक्तम्। एतत् सर्वम् उपादानत्वे सति घटते। उपादान उपादेयोः तादात्म्यं भवति मृद्घटयोरिव। एवञ्च उपादानत्वम् अवश्यं कल्पनीयम्। अपि च यत् प्रयन्ति अभिसंविशन्ति इत्युक्तम्। परमात्मनि विलयं प्राप्नोति इति। विलयाधारत्वं, विलयो नाम कः? तादात्म्येन अवस्थानम्। विलयो नाम उपादान तादात्म्येन अवस्थानम् इत्यर्थः। कार्यपदार्थस्य विलयो नाम उपादान तादात्म्येन अवस्थानम्। उपादान तादात्म्येन अवस्थानम्। तर्हि परमात्मनि विलयं प्राप्नोति इत्युक्ते परमात्मनः उपादानत्वं वक्तव्यम्। एवञ्च उपादानत्वं बहुत्र श्रुतम्। इदञ्च उपादानत्वं यदि वक्तव्यं तर्हि कीदृशं तदुपादानत्वं परमात्मनः प्रपञ्चं प्रति? अधिष्ठानत्वम् इति, विवर्तोपादानत्वम् इति वक्तव्यम्। विवर्तकारणम् इति प्रसिद्धिः अस्ति। विवर्तकारणम् इत्यस्य अधिष्ठानम् इत्यर्थः। किं नाम अधिष्ठानत्वम्? आरोपकारणीभूत अविद्याश्रयत्वं, मायाश्रयत्वम्, अज्ञानाश्रयत्वम् इति वक्तव्यम्। आरोपकारणीभूत अज्ञानाश्रयत्वम् अधिष्ठानत्वम्। तर्हि अन्ततो गत्वा एतत् सर्वम् अस्तु, मया प्रक्रियारीत्या उच्यते, तावद्दूरं नापेक्षते इदानीं। मायाम् अघटयित्वा परमात्मनो जगत्कारणत्वं निरूपयितुं न शक्यते इति युक्त्या पर्यालोचयितुं शक्नुमः। श्रुतार्थापत्या पर्यालोचयितुं शक्नुमः। वस्तुगत्या श्रुतिरपि तथा अङ्गीकरोति। श्वेतश्रुतरोपनिषदि ते ध्यानयोगानुगताः अपश्यन् मायात्मशक्तिं देवात्मशक्तिं स्वगुणैर्निगूढाम् इति एका श्रुतिः। श्वेताश्रुतरोपनिषदि इयं श्रुतिरस्ति। ते ध्यानयोगानुगताः अपश्यन् देवात्मशक्तिं स्वगुणैर्निगूढाम् इति। ते ऋषयः ध्यानयोगानुगताः सन्तः अपश्यन्, किम् अपश्यन्? देवात्मशक्तिं, काञ्चन शक्तिम् अपश्यन्। कीदृशीं शक्तिं? स्वगुणैर्निगूढाम्। स्वगुणाः इत्युक्ते सत्त्वरजस्तमो गुणाः। तैः गुणैः सहितां काञ्चन शक्तिम् अपश्यन् इत्यस्ति। इमे ऋषयः किमर्थं ध्यानम् अकुर्वन् इत्युक्ते ब्रह्मणः जगत्कारणत्वं कथम् इत्यन्वेषमाणाः इमे ऋषयः तपः अकुर्वन्। ब्रह्म जगत्कारणम् इत्युच्यते। कथं ब्रह्म जगत्कारणं भवति? निर्गुणस्य ब्रह्मणः कथं जगत्कारणत्वम् इत्येवं विचारं कुर्वन्तः विचारस्य फलम् उत्तरं किं लब्धवन्तः ध्यानयोगं गत्वा इत्युक्ते काचन शक्तिरस्ति इति, तया शक्त्या सृज्यते इति। अस्तु, इयं शक्तिः
पारमार्थिकी शक्तिः इति तैः दृष्टं वा इत्युक्ते न दृश्यते। मायामेतां तरन्ति ते इत्यपि अस्ति। मायायाः ज्ञानेन तर्तव्यत्वम् उक्तं, ज्ञानेन नाश्यत्वम् उक्तं। तस्मात् तत्र विनाश्यत्वम् उक्तं, जगत्कारणत्वम् उक्तं, सर्वं श्रुत्या उच्यते। भूयश्चान्ते विश्वमाया निवृत्तिः इत्यस्ति। विश्वमाया इति प्रयोगः, विश्वकारणीभूता माया, इयमेव विश्वमाया इत्युच्यते। माया शब्दप्रयोगेणैव ज्ञायते अयं प्रपञ्चः पारमार्थिको न इति। कथं ज्ञायते इत्युक्ते माया इति शब्दः लोके मोहकशक्तिः इत्यस्मिन् अर्थे प्रयुज्यते, मोहिका शक्तिः। एवञ्च मायया यत् दृश्यते इत्युक्ते वस्तुगत्या अविद्यमानं दृश्यते इत्यर्थः तथैव लभ्यते इति ब्रूमः। एवञ्च एतादृशश्रुतिपरीक्षणेन इदं निश्चीयते, इमाः भूतभौतिकसृष्टयः सर्वाः अपि परमात्मनः अविद्याविलासेन अथवा मायाविलासेनैव निर्मिताः वर्तन्ते इत्येवं रीत्या अद्वैतसिद्धान्ते जगन्मिथ्यात्ववादः इत्यादिकम् उपस्थापितमस्ति। पर्याप्तम्। एतावता मङ्गलश्लोकस्य विचारं परिसमाप्य अग्रे गच्छामः। प्रथमः श्लोकः समाप्तः इति चिन्तयामः। अन्यान् श्लोकान् पठामः। यदन्तेवासि पञ्चास्यैः निरस्ताः भेदिवारणाः। पठ्यताम्। यदन्तेवासि पञ्चास्यैः निरस्ताः भेदिवारणाः तं प्रणौमि नृसिंहाख्यं यतीन्द्रं परमं गुरुम्। कः अर्थः? यदन्तेवासि पञ्चास्यैर्निरस्ताः भेदिवारणाः तं नृसिंहाख्यं यतीन्द्रं परमं गुरुं प्रणौमि। नृसिंहाख्यः, नृसिंहः इति आख्या यस्य सः नृसिंहाख्यः, तं यतीन्द्रं यतिश्रेष्ठं, यतीनाम् इन्द्रः यतीन्द्रः यतिश्रेष्ठः इत्यर्थः। तं परमं गुरुं प्रणौमि। स च कीदृशः इत्युक्ते तस्य विशेषणमुच्यते। किमुच्यते? यदन्तेवासि पञ्चास्यैः भेदिवारणाः निरस्ताः तं भेदिवारणाः। वारणशब्दस्य गजः इत्यर्थः। भेदिन एव वारणाः, भेदिवारणाः। के भेदिनः? भेदः अस्य अस्ति इति भेदी, भेदः अस्य अस्ति इति भेदी। भेदः जीवब्रह्मणोः भेदः। तात्विकरूपेण पारमार्थिकरूपेण यस्य सम्प्रदाये वर्तते सः भेदी इत्युक्ते केवलं मध्वाचार्यसम्प्रदाये ये भवन्ति ते इत्येव न। अद्वैतमतं विहाय अन्ये सर्वेपि भेदिन एव, भेदवादिन एव। योगमतं, साङ्ख्यमतं, नैयायिकमतं, वैशेषिकमतं, सर्वत्रापि ईश्वर जीवेश्वर भेदं स्वीकृत्य एव तत्सर्वमपि मतं प्रवृत्तमस्ति। तस्मात् ते सर्वेपि भेदिनः। एवञ्च भेदिरूपाः ये वारणाः, गजाः, ते निरस्ताः। कैः? यदन्तेवासि पञ्चास्यैः अन्तेवासिनः शिष्याः। अन्तेवासिरूपैः पञ्चास्याः सिंहाः। पचि विस्तारे इति धातुः, विस्तृतास्यः इत्यर्थः। पञ्चास्यो नाम पञ्चसङ्ख्याकम् आस्यं वर्तते इति न, विस्तृतास्यः इत्यर्थः। पञ्चास्य इति सिंहः उच्यते। एवञ्च यस्य अन्तेवासिन एव समर्थाः वर्तन्ते परमतखण्डने, तादृशं नृसिंहाख्यं यतीन्द्रं गुरुं प्रणौमि। अग्रे श्रीमद्वेङ्कटनाथाख्यान् वेलाङ्गुडिनिवासिनः जगद्गुरूनहं वन्दे सर्वतन्त्रप्रवर्तकान्। श्रीमद्वेङ्कटनाथाख्यान् वेलाङ्गुडिनिवासिनः जगद्गुरून्। सन्यासिश्रेष्ठाः इत्यपि प्रतीयते, अथवा आदरवशात् जगद्गुरुत्वम् उक्तं स्यात्। जगद्गुरुः इति शब्दप्रयोगः यद्यपि इदानीम् अस्माभिः सन्यासिश्रेष्ठेषु क्रियते, जगद्गुरवः श्रीचरणाः इति, परन्तु ग्रन्थेषु तथा संस्कृतग्रन्थेषु जगद्गुरुशब्दः श्रीचरणेषु प्रयुज्यते इति तथा नियतता नास्ति। आदरविशेषेण जगतः सर्वस्यापि गुरुत्वं यः अर्हति सः सन्यासी भवेत् इति कोऽपि नियमो नास्ति। एवञ्च वेङ्कटनाथाख्याः ये भवन्ति ते सन्यासिनः इति जगद्गुरुशब्देन कल्पयितुं न शक्यते। किमर्थम् इत्युक्ते इदानीम् अस्माकं तथा व्यवहारे विद्यमाने सत्यपि ग्रन्थेषु तथा जगद्गुरुः इति शब्दः सन्यासीषु प्रयुज्यते इति तु नास्ति। तस्मात् एते आचार्य एतेषां
महान्तः आचार्याः केचन भवितुमर्हन्ति। श्रीमद्वेङ्कटनाथाख्यान् वेलाङ्गुडिनिवासिनः, वेलाङ्गुडि इति कश्चन ग्रामविशेषः अत्रैव वर्तते। तत्र निवासिनः ये वेङ्कटनाथाख्याः तान् सर्वतन्त्रप्रवर्तकान्, सर्वशास्त्रेषु प्रवर्तकान्, अध्यापनादिना प्रवर्तकान् तान् वन्दे। अनन्तरं येन चिन्तामणौ टीका दशटीका विभञ्जिनी तर्कचूडामणिर्नाम कृता विद्वन्मनोरमा। इतोपि अग्रिमश्लोकः। तेन बोधाय मन्दानां वेदान्तार्थावलम्बिनी धर्मराजाध्वरीन्द्रेण परिभाषा वितन्यते। चतुर्थपञ्चमश्लोकयोः एकवाक्यता अस्ति। येन तेन इत्यस्ति। इत्युक्ते स्वकीयां प्रशस्तिं वदति स्वस्य प्रामाण्यसम्पादनाय। येन धर्मराजाध्वरीन्द्रेण चिन्तामणौ टीका, चिन्तामणिः नाम तत्त्वचिन्तामणिः, गङ्गेशोपाध्यायेन कृतः प्रसिद्धो ग्रन्थः, नव्यन्यायस्य मूलभूतो ग्रन्थः तत्त्वचिन्तामणिः। तस्य तत्त्वचिन्तामणेः टीका विद्वन्मनोरमा टीका, दशटीका विभञ्जिनी टीका। पूर्वं विद्यमानानां दशटीकानां व्याख्यानानां खण्डनं कुर्वती इयं टीका। तर्कचूडामणिः इति नाम। तर्कचूडामणिर्नाम, तर्कचूडामणिर्नाम इत्यत्र नामशब्दस्य नामधेयम् इत्यर्थो न, अन्यथा तर्कचूडामणि नाम इति वक्तव्यम्। इदं कथमस्ति, क्रियाविशेषणं। तर्कचूडामणिर्नाम टीका कृता, तर्कचूडामणि नामक टीका इति न, तर्कचूडामणि नाम मणिः इति नाम इति इत्यर्थे। तर्कचूडामणिः इति इति इत्यर्थे नामशब्दः। तन्नाम इत्युच्यते खलु अस्माभिः, तादृशनामशब्दः अव्ययम्। तर्कचूडामणिर्नाम विद्वन्मनोरमा काचन टीका कृता अस्ति। तेन तया टीकया स्वकीयं सामर्थ्यं सर्वैः ज्ञातुं शक्यते। एवञ्च एतादृशसामर्थ्यवता तेन धर्मराजाध्वरीन्द्रेण इदानीं किं क्रियते? मन्दानां बोधाय प्रविविक्षूणां बोधाय इत्यर्थः। शास्त्रे प्रविविक्षूणां बोधाय वेदान्तार्थावलम्बिनी, वेदान्तार्थः वेदान्तप्रमेयं, तत्प्रमेयम् अवलम्ब्य कृता इयं परिभाषा वितन्यते, क्रियते। धर्मराजाध्वरीन्द्रेण परिभाषा वितन्यते इति मङ्गलश्लोकाः समाप्ताः। अग्रे इह खलु धर्मार्थकाममोक्षाख्येषु चतुर्विधपुरुषार्थेषु मोक्ष एव परमपुरुषार्थः न स पुनरावर्तते इति श्रुत्या तस्य नित्यत्वावगमात्। इह खलु धर्मार्थकाममोक्षाख्येषु चतुर्विधपुरुषार्थेषु चत्वारः पुरुषार्थाः सन्ति। धर्मः, अर्थः, कामः, मोक्षः। के ते? धर्मो नाम कः, अर्थो नाम कः, कामो नाम कः, मोक्षो नाम कः? किमुच्यते? धर्मो नाम वेदेन प्रयोजनमुद्दिश्य विधीयमानो अर्थः। वेदेन प्रयोजनमुद्दिश्य विधीयमानः धर्मः। अर्थो नाम धर्म सम्पद्विशेषः। कामो नाम इच्छा, इच्छा इति न, इच्छा इति न वक्तव्यम्। इच्छायाः पुरुषार्थत्वं नास्ति। पुरुषार्थो नाम कः? पुरुषेण अर्थ्यते, पुरुषेण अर्थ्यते इति पुरुषार्थः। पुरुषेण इच्छा न अर्थ्यते। मम इच्छा भवतु इति काचन इच्छा न भवति। इच्छायाः इच्छाविषयत्वं नास्ति। तस्मात् कामशब्देन काम्यः विषयः उच्यते। इच्छाविषयाः उच्यन्ते। इच्छाविषयाः इति सर्वेपि इच्छाविषयाः भवन्ति, परन्तु को विशेषः इत्युक्ते साक्षात् भोगसाधनत्वेन ये पदार्थाः इच्छाविषयाः भवन्ति ते कामाः। परन्तु अर्थपदेनैव लभ्यते, न लभ्यते। अर्थस्तु साक्षात् भोगसाधनम् इति न। अर्थः किमर्थम् उपयुज्यते? साक्षात् भोगसाधनीभूतानां विषयाणाम् उपलब्ध्यर्थम् अर्थः अन्विष्यते। धनम् इति किमर्थं स्थाप्यते इत्युक्ते यदा भोगः अपेक्षते, विषयसामग्री अपेक्षते, विषयसामग्री प्राप्त्यर्थं धनम् अपेक्षते। एवञ्च अर्थो वर्तते इति कृत्वा भोगो भवति इति न, अर्थेन विषयं सम्पाद्य भोगो भवति।
एवञ्च अर्थेन विषयं सम्पाद्य भोगो भवति इति यदा उच्यते तत्रत्यः यः विषयपदार्थः स एव कामशब्देन उच्यते। तस्य दृष्टद्वारा साधनम् अर्थः, अदृष्टद्वारा साधनं धर्मः इति। एवं धर्म अर्थ कामाः एते त्रयः संसारान्तर्गताः पुरुषार्थाः। मोक्षस्तु संसारनिवृत्तिपूर्वकः। त्रयः पुरुषार्थाः संसार अनुवृत्तिपूर्वकः। मोक्षस्तु तन्निवृत्तिपूर्वकः, संसारनिवृत्तिपूर्वकः। संसारनिवृत्तिरेव वा मोक्षः, अथवा संसारनिवृत्तिपूर्वकः आनन्दविशेषो मोक्षः, स्वरूपानन्दविशेषो मोक्षः इति। एतेषु चतुर्विधपुरुषार्थेषु मोक्ष एव परमपुरुषार्थः। मोक्ष एव परमपुरुषार्थः। परमपुरुषार्थो नाम कः? नित्यः पुरुषार्थः। तत् कथं ज्ञायते? न स पुनरावर्तते इति श्रुत्या तस्य नित्यत्वावगमात्। मोक्षस्तु सकृत् प्राप्तः पुनः न अपगच्छति, तदा एव मोक्षः इति व्यवहारः, अन्यथा मोक्ष इति व्यवहारो नास्ति। इतरत् त्रयमपि अपगच्छति, नाशो भवति तस्य। एवञ्च परमत्वं नित्यत्वं। परमपुरुषार्थो नाम नित्यपुरुषार्थः। नित्यत्वे च श्रुतिप्रमाणम्। नित्यत्वे, मोक्षस्य नित्यत्वे श्रुतिः प्रमाणं। न स पुनरावर्तते, सः मोक्षं प्राप्तः पुनः संसारं न आवर्तते, संसारे पुनः न पतति इति श्रुत्या उक्तम्। अस्तु, अनया श्रुत्या मोक्षः नित्यः पुरुषार्थः इति ज्ञायते। मोक्ष एव नित्यपुरुषार्थः इति कथं ज्ञायते? मोक्ष एव परमपुरुषार्थः इति कथं ज्ञायते इत्युक्ते तदपि प्रमाणान्तरेण ज्ञायते। इतरेषां त्रयाणां तु प्रत्यक्षेण तद्यथेह कर्मजितो लोकः क्षीयत एवामुत्र, तद्यथा इह कर्मजितो लोकः क्षीयते एवमेव अमुत्र पुण्यचितो लोकः क्षीयते, लोकः क्षीयते इत्यादि श्रुत्या च अनित्यत्वावगमात्। क्षकारस्य पूर्वं यदा विसर्गो भवति तदा उच्चारणं कर्तव्यं तस्य। लोकः क्षीयते। इतरेषां त्रयाणां पुरुषार्थानां तु प्रत्यक्षेण, प्रत्यक्षेणापि क्षयो दृश्यते। कस्य? तत् धर्मार्थकामानाम्। एवं धर्मार्थकामानां त्रयाणामपि इहलोके पुरतः विद्यमानाः केचन कामाः भवन्ति, विषयाः। पुरतो विद्यमानम् अर्थः, विद्यमानः अर्थो भवति। प्रत्यक्षेण न गृह्यते। धर्मस्य तु क्षयः यद्यपि प्रत्यक्षेण न गृह्यते, परन्तु श्रुत्या गृह्यते। कया श्रुत्या? तद्यथा इह कर्मचितो लोकः क्षीयते एवमेव अमुत्र पुण्यचितो लोकः क्षीयते इत्यादि श्रुत्या च अनित्यत्वावगमात् इति लिखितम्। तत्र शङ्का कर्तव्या, धर्मस्य अनित्यत्वविषये एव शङ्का कर्तव्या। धर्मः कथम् अनित्यो भवति इत्युक्ते श्रुत्या इत्युक्तम्। किञ्चित् विहितं कर्म अनुष्ठितं, तेन अनुष्ठानेन कश्चन पुण्यविशेषो जातः। धर्मशब्देन विहितं कर्मापि उच्यते, तज्जन्य पुण्यविशेषोऽपि उच्यते। इदं पुण्यं चिरं तिष्ठति इति कथयामश्चेदपि न नित्यं तिष्ठति, तस्य क्षयो भवति। भोगेन क्षयो भवति, अवश्यं भवति। भोगेन अवश्यं पुण्यं क्षीयते, अन्येनापि उपायान्तरेणापि क्षीयते। कीर्तनेन क्षीयते इत्युच्यते। भोगेन तु अवश्यं क्षीयते। एवञ्च पुण्यस्य नित्यत्वं नास्ति इति श्रुत्या उच्यते इति वदति। पुण्यस्य, धर्मस्य चिरं नित्यफलत्वम् अपि श्रुत्या उच्यते खलु इति काचन शङ्का भवति। अपाम सोमम् अमृता अभूम, अगन्मज्योतिरविदाम देवान् इति काचन श्रुतिः। अपाम सोमं, वयं सोमम् अपाम, सोमं पीतवन्तः, तेन किं भवति? अमृता अभूम, अमृतत्वं भवति अस्माकम् इति एका श्रुतिः। अक्षय्यं ह वै चातुर्मास्य याजिनः सुकृतं भवति इति अन्या श्रुतिः। अक्षय्यं, क्षयरहितं, सुकृतं कस्य भवति? चातुर्मास्य याजिनः। अक्षय्यं ह वै चातुर्मास्य याजिनः सुकृतं भवति। एवञ्च एतादृशश्रुत्या धर्मस्यापि नित्यत्वमुच्यते। तर्हि कया श्रुत्या उच्यमानम् अस्माभिः स्वीकर्तव्यम् इति विचारः कर्तव्यः। तदानीम् एवं निर्णयो भवति, दुर्बलया श्रुत्या प्रबला श्रुतिः बाध्यते। श्रुतौ श्रुत्योर्मध्ये कथं प्राबल्यदौर्बल्यभावः कथं भवति इत्युक्ते अवश्यं भवति। या श्रुतिः स्वार्थतात्पर्यवती,
या श्रुतिः स्वार्थतात्पर्यवती सा प्रबला, या अन्यार्थं प्रवृत्ता सा दुर्बला इति वक्तुं शक्यते। तर्हि कथं निश्चेतव्यम्? अक्षय्यं ह वै चातुर्मास्ययाजिनः सुकृतं भवति इति श्रुतिः चातुर्मास्ययाजिनः यत् सुकृतं तस्य नाशो नास्ति इत्येतत् प्रतिपादनार्थमेव आगता न वा इति विचारणीयम्। न आगता, अर्थवादत्वं स्वीक्रियते। अर्थवाद एव सः। कथम् इत्युक्ते तद्यथा इह कर्मचितो लोकः क्षीयते एवमेव अमुत्र पुण्यचितो लोकः क्षीयते इति श्रुतिः स्वार्थतात्पर्यवती वर्तते। तया श्रुत्या यदुच्यते तस्मिन् अर्थे तस्याः श्रुतेः तात्पर्यमस्ति। तत् कथं निश्चीयते इति चेत् तात्पर्यलिङ्गेन निश्चीयते। किं तात्पर्यलिङ्गम् अत्र उपलभ्यते इत्युक्ते उपपत्तिः। उपक्रमोपसंहारौ अभ्यासः अपूर्वता फलम् अर्थवादः उपपत्तिः इत्यस्ति किल। उपपत्तिः इत्येकं तात्पर्यलिङ्गम् अस्ति। उपपत्तिर्नाम युक्तिः। मानान्तरेण अविरुद्धत्वप्रतिपादनाय युक्तिरुच्यते। यदि काचन युक्तिरुच्यते तदा युक्तिसहकृता श्रुतिः युक्तिमुखेन स्वार्थम् उपस्थापयन्ती श्रुतिः केवलं प्रस्तावनारूपेण स्वार्थम् उपस्थापयन्त्याः श्रुतेः अपेक्षया प्रबला भवति। अक्षय्यं ह वै चातुर्मास्ययाजिनः सुकृतं भवति इति श्रुतिः एवं भवति इति वदति तावदेव, तत्र किञ्चित् युक्तिं न कथयति। इयं श्रुतिः तथा न। तद् यथा इह कर्मचितो लोकः क्षीयते एवमेव अमुत्र पुण्यचितो लोकः क्षीयते। कुतः? पुण्यचितत्वात् इति हेतुं दर्शयति, दृष्टान्तमपि प्रदर्शयति। एवञ्च अनुमानमुखेन स्वार्थम् उपस्थापयति। अमुत्र पुण्यचितो लोकः क्षीयते। कुतः? चितत्वात्, चितत्वं न पुण्यचितत्वात्, जन्यत्वात् इत्यर्थः। दृष्टान्तः यथा इह कर्मचितो लोकः। इह अस्मिन् लोके कर्मणा सम्पादितः लोकः, लोकशब्देन विषयः उच्यते। लोक्यते इति लोकः। कर्मव्युत्पत्त्या लोकशब्दः विषयपरः। एवञ्च इह अस्मिन् लोके कर्मणा सम्पादितः यः विषयः सः क्षीयते। यथा कुतः क्षीयते? जन्यत्वात्। तद्वदेव लोकान्तरे अपि पुण्येन आर्जितो विषयः क्षीयते एव इति जन्यत्वहेतुना स्वार्थं, जन्यत्वहेतुम् उपस्थाप्य स्वार्थं बोधयन्ती इयं श्रुतिः प्रबला भवति, स्वार्थतात्पर्यवती भवति। तस्मात् तादृशश्रुतिविरोधेन अन्याः श्रुतयः उपेक्षणीयाः। उपेक्षणीयाः इत्युक्ते अर्थवादमात्रं। तर्हि अनुमाने पक्षः कः प्रकृते? अमुत्र कर्मचितो लोकः, पुण्यचितो लोकः। पुण्यचितो लोकः पक्षः। एवं पुण्यचितो लोकः पक्षः। पुण्यार्जितो लोकः, पुण्यजन्यो विषयः। ध्वंसप्रतियोगित्वं साध्यं। ध्वंसप्रतियोगित्वं साध्यं। जन्यत्वं हेतुः। कर्मचितो लोकः दृष्टान्तः। कर्मचितो लोकः, कर्मजन्यः लोकः। कर्मजन्यः लोकः विषयः। एवञ्च युक्तिसहकृतश्रुति युक्तिरहितश्रुत्योर्मध्ये युक्तिसहकृता श्रुतिः प्रबला इति न्यायेन किं निश्चीयते? यद्यपि उभयत्र श्रुतिरस्ति परन्तु तेषां लोकानां नित्यत्वं न वक्तुं शक्यते। तस्मात् धर्मः क्षीयते एव। क्षीणे पुण्ये मर्त्यलोकं विशन्ति इत्यादि स्मृतयश्च तत्र प्रमाणं। स्मृतिः सा प्रमाणं, गीतावाक्यम्। एवं रीत्या चतुर्विधपुरुषार्थेषु मोक्ष एव परमपुरुषार्थः इति निश्चितं भवति। स च मोक्षः कथं भवति इत्युक्ते स च ब्रह्मज्ञानात् भवति इति ब्रह्म तज्ज्ञानं तत्प्रमाणं च सप्रपञ्चं निरूप्यते। स च मोक्षः ब्रह्मज्ञानात् भवति इत्युक्तम्। एवञ्च ब्रह्मज्ञानं मोक्षस्य कारणम् इति ज्ञायते। तर्हि मोक्षोऽपि ब्रह्मज्ञानजन्यः इति कृत्वा अनित्यः स्यात् इति शङ्का कर्तव्या। तस्यां शङ्कायां किम् उत्तरम्? ब्रह्मज्ञानेन मोक्षो जायते इत्यभिप्रायेण ब्रह्मज्ञानस्य मोक्षं प्रति कारणत्वं नोच्यते। किन्तु मोक्षस्तु नित्यपदार्थ, तद्विषये अनन्तरं विचारयिष्यामः। कथं मोक्षस्य जन्यत्वं नास्ति इत्युक्ते मोक्षस्वरूपं किमिति उक्त्वा तत्र समर्थनं कर्तव्यम्। अस्माकम् अद्यतनसमयः समाप्तः, 8:00 जातम्। एतावता आद्यः पाठः उपसंह्रियते। यदविद्या विलासेन भूतभौतिकसृष्टयः तन्नौमि परमात्मानं सच्चिदानन्दविग्रहम्।